एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम् मौञ्जी कृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुविलसत्मौलिं वन्देऽहं गणनायकम् मूषिकोत्तममारुह्य देवासुरमहाहवे युध्यकामं महावीर्यं वन्देऽहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्राम्बरधरं देवं वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्व सिद्धविद्याधरे सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्मचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणाष्टकमिदं पुण्यं भक्तियो पठे नरा विमुक्तसर्वपावनो रुद्रलोकं च गच्छति।